ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः। अद एकोनविंशोऽध्यायः। मैत्रेय उवाच अवधार्य विरिञ्जस्य निर्व्यलीकामृतं वचः प्रहस्य प्रेमगर्भेण तदपाङ्गेन सोगृहीत् ततः स पद्मं मुगन्तश्चरन्दमकुदो भयं जघानोत्पद्य गदया हनावसुरमक्षजः सा हता तेन गदया विगदा भगवत्करात् विकूर्णिदापदद्रेजे तदद्भूतमिवाभवत् स तदा लब्धतीर्थोऽपि न बबाधे निरायुधम् मानयन् समृद्धे धर्मम् विक्ष्वक्सेनं प्रकोपयन् गदायामपविद्धायाम् हाहाकारे विनिर्गदे मानयामास तद्धर्मम् सुनाभं चास्मरद्विभुः तं व्यग्रचक्रं दिदिपुत्रादमेन स्वपार्षदमुख्येन विसज्जमानं चित्रावाचो तदिद्विदां केचराणां तत्रास्मासन् स्वस्तिते मुञ्जहीति सदं निशां यातरथाङ्गमग्रदो व्यवस्थितं पद्मपलाशलोचनं विलोक्य चामर्ष परिप्लुतेन्द्रियो रुषा स्वदन्दच्छदमादशश्वसन् करालदं चक्षुर्वां संशचाक्षोर्दहन्निव अभिप्लुत्य स्वगदया हदोऽसीत्यानहन्नद्धरिं पदास्यव्येन तां साधो भगवान् यज्ञसूकरः लीलयामिषदशत्रोः प्राहरद्वातरं हसम् आहच्चायुधमादस्व खडस्वत्वं जगीषसि इत्युक्तसस्तदा भूय ताडयन् व्यनदद्भृशम् तां स आबत्तदीं वीक्ष्य भगवान् समवस्थितः जग्राहलीलया प्राप्तं गरुत्मानिव पन्नगीं स्वपौरुषे प्रतिहते हदमानो महासुरः नैचद्गदां दीयमानां हरिणा विगदप्रभः जग्राहत्रिशिखं शूलं ज्वलज्वलनलोलुपं यज्ञाय धृतरूपाय विप्रायाभिचरन् यथा तदोजसा दैत्यमहाबडार्पितं चकासदद्धः उदीर्णदीदिति चक्रेण चिच्छेदनिशातनेमिना हरिड्यधाताक्ष्यपदत्रमुञ्चितं वृग्नेष्वशूले बहुधारिणा हरेके प्रत्येत्य विस्तीर्णमुरो विभूतिमत् प्रवृद्धरोषस्य कठोरमुष्टिना नदन् प्रहित्यान्दरधीयतासुरः तेनेदमाकदक्षत्तर् भगवानादिसूकरः नाकम्बदमना क्वापि स्रजाकद इव द्विपः अधोरुद्धा सृजन्मायां योगमायेश्वरे हरौ यां विलोक्य प्रजास्तत्र मेनिरेस्योपसंयमम् प्रबभुर्व्याय वञ्चाण्डा तमप्पां सवमैरयन् दिग्भ्यो निपेतु ग्रावाण क्षेपणै प्रहिता इव द्यौर्नष्टभगणाभ्रौ कस्य विद्युत्स्तनयद्भुनुभिः वर्षदद्भिः पूकेश सृग्विणन्मूत्रास्थीनि चासकृत् गिरयः प्रत्यदृश्यन्द नानायुधमुचो नख दिग्वाससो यादुधान्य शूलिन्यो मुक्तमूर्धजाः बहुभिर्यक्षरक्षोभिः पत्यस्वरक्तः कुदञ्जरैः आततायिभिरुत्सृष्टा हिंस्रावाच वाचोति वंशसै वैशसाखां प्रादुष्कृतानामायानाम् आसुरीणां विनाशयद् सुदर्शनास्त्रं भगवान् प्रायुङ्क्तः दयिदं कृपात् तदादिते सत्समभवत् सहसा हृदि वेपदुः स्मरन्त्या भर्तुरादेशं स्तनाचासृक्प्रशुश्रुवे विनष्टासु स्वमायासु भूयश्चाव्रज्य केशवं रुषोपगूहमानोमुं ददृश्येवस्थितं बहिः तं मुष्टिभिर्विनिघ्नन्दं वज्रसारैरधोक्षजः करेण कर्णमूलेहन् यदा त्वाष्ट्रं मरुत्पतिः स आहतो विश्वजिदाख्यभग्नया परिभ्रमद्गात्र उतस्थलोजनः विशीर्णबाह्वं कृशिरोरुहोपतद्विता नागेन्द्रो लुलितो नभस्वतां क्षितौ शयानं तमकुण्डवर्चसं करालदंष्ट्रं परिदष्टदच्छदम् अजादयो वीक्ष्य शशंसुरागदा
अहो इमां को नु लभेद संस्थितम् यं योगिनो योगसमाधिनारको ध्यायन्ति लिङ्गादसदो मुमुक्षया तस्यैष दैत्य ऋषभपदाहदो मुखं प्रपश्यस्तनुमुत्ससर्जह्य एतौ तौ पार्षदावस्य शापाद्यातवा सद्गतिं पुनः कतिपयैस्थानं प्रपत्स्येतेह जन्मभिः देवा ऊचुः नमो नमस्ते किल यज्ञतन्दवे स्थितौ गृहीतामलसत्त्वमूर्तये दिष्ट्या त्वतोऽयं जगदामरुन्धद त्वत्पादभक्त्या वयमीश निर्वृताः मैत्रेय उवाच एवं हिरण्याक्षमहसह्य विक्रमं ससादयित्वा हरिरादिसूकरः जगामलोकं स्वमखण्डितोत्सवं समीडितपुष्करभिष्टरादिभिः मया यदानुक्तमवादिते हरेः कृतावतारस्य सुमित्रचेष्टितं यदा हिरण्याक्ष उदारविक्रमो महामृदे क्रीडनवन्निराकृतः सूत उवाच इति कौशारवाक्यादा आमाश्रुत्य भगवत्कथां चत्तानन्दं परं लेभे महाभागवतो द्विज अन्येषां पुण्यश्लोकानाम् उद्धाम यशसां तदा सदाम् उपश्रुत्य भवेन्मोदः श्रीवत्साङ्गस्य किं पुनः योगजेन्द्रं तजक्षग्रस्तं ध्यायन्तं चरणाभुजं क्रोशन्दीनां करेणूनां कृच्छत्रो मोजयद्रुदं तं सुखाराध्यमुज्रिभिरनन्यः शरणैर्नभिः कृतज्ञको नः सेवेत दुराराध्यमसाधुभिः यो वै हिरण्याक्षपदं महाद्भुतं विक्रीडितं कारणसूकरात्मनः शृणोति गायत्यनुमोदतेञ्जसा विमुच्यते ब्रह्मपदादभिद्विजाः एतन्महापुण्यमलं पवित्रं धन्यं यशस्यं वदमायुराशिसां प्राणेन्द्रियाणां युधिशौर्यवर्धनं नारायणोन्दे गदिङ्गशृण्वदाम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षपदो नैमेकोनविंशोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।